यज्ञ प्रजापति यदस्मे पशून यज्ञन्ति यज्ञादेवदत् यज्ञं प्रयुङ्क्ते अश्वन्दोपरङ्गो मृगं दानकृष्ठालभते सेनामुखमेव तत्सज्ञोष्यति तस्मात् राजमुखं भावुकम् आग्नेयं कृष्णग्रीवं पुरस्ता ललाटे पूर्वाग्निमेव दङ्कुरुते तस्मात् पूर्वाग्निं पुरस्ता स्थापयन्ति पौष्णवन्वञ्जम् अन्नं वैभूषा तस्मात् पूर्वाग्नि ऐन्द्रावौष्णमुपरिष्टाद् ऐन्द्रो वैराजन्यो पूषा अन्नाद्येनैवैनमुभयदः परि तस्मात्राजन्यो मादो भावुकः आग्नेयौ कृष्णग्रीवौ बाहुः बाहुवोरेव वीर्यं धत्ते तस्मात्राजन्यो बाहुवरी भावुकः त्वाश्रौलोहरसख्यौ सख्योः सख्योरेव वीर्यं धत्ते तस्मात्राजन्य ऊरुवरी भावुकः सिधिपृष्ठौ बारहस्पत्यौ पृष्ठे ब्रह्मवर्चसमेवोपरिष्टात् धत्ते अथो वैते पर्यूहते तस्मात्राजन्यः सन्नद्धो वीर्यं करोति धात्रे पृषोदरमधस्तात् प्रतिष्ठाने वैदाङ्गुरुते अथो इयं वैधाता अस्यामेव प्रतिष्ठति शौर्यं बलक्षं पुच्छे उच्छेदमेव दङ्गुरुते तस्मादुच्छेदं भये प्रजा अभिसग्श्रयन्ति शतमानं भवति शतायुः पुरुषस्य देन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओ गोविन्द गोविन्द यनि कोलुवरे गोविन्द यनि कोलुवरे गोविन्द गोविन्द यनि कोलुवरे गोविन्द यनि कोलुवरे गोविन्द गोविन्द यनि कोलुवरे ्युतायनि आडरे पुरुषोत्तमायनि पोगडरे हरियच्युतायनि आडरे पुरुषोत्तमायनि पोगडरे परमपुरुषायनि पलुकरे సిరివరయను చును చెలగరే జనుడు పరమ పురుషాయని పలుకరే సిరివరయను చును చెలగరే జనుడు ని కొలువరే గోవిందాయని కొలువరే గోవింద గోవిందయని కొలువరే ఆ
ಅಂಡಜ ವಾಹನು ಕೊನಿಯಾಡರೆ ಪಾಂಡವ ವರದಾಯನಿ ಪಾಡರೆ ಅಂಡಜ ವಾಹನು ಕೊನಿಯಾಡರೆ